च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय चावविन्दते नमो वर्मिणे च वरूपिणे च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो दृष्टवे च प्रमुषाय च नमो दूताय च प्रहिताय नमो निषङ्गिने केशुजिमते च नमः स्नेषवेझायुवे च नमः स्वायुधाय च सुधन्वने च नमः सूर्याय च मध्याय च नमः काश्याय च नीत्याय नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च कूप्याय चावश्याय च नमो वर्ष्याय चावर्ष्याय च नमो मेघ्याय च विद्युज्याय